ఓం నమ శివాయ శ్రీ శివద్వాదశనామ స్తోత్రం ఈ ద్వాదశనామ స్తోత్రం అద్భుతమైనటువంటి శివుడి యొక్క పన్నెండు నామాలని స్మరించే స్తోత్రం ఎన్నో ఘోరమైన పాపాలు చేసి తమ తప్పులను తెలుసుకుని ప్రాయశ్చిత్తం కోసం తపన పడేవారికి ఇది ఒక దివ్యమైన మార్గం ఈ స్తోత్రాన్ని మూడు సంధ్యలలో పారాయణం చేయటం వలన భయంకరమైన పాపాల నుండి విముక్తి కలిగి ఆ వ్యక్తి అంత్యమున రుద్రలోకాన్ని చేరగలడని ఫలశ్రుతి प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयः शङ्करो ज्ञेयश्चतुर्थो वृषभध्वजः पञ्चमः कृत्तिवासाश्च षष्टः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमोऽ दशमः पार्वतीपतिः रुद्र एकादशश्चैव द्वादश शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव गोघ्नश्च ब्रह्म गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मोच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयः शङ्करोग्नेयश्चतुर्थो वृषभध्वजः पञ्चमः कृत्तिवासाश्च षष्टः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमोऽनेयो दशमः पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव गोघ्नश्च ब्रह्म गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयः शङ्करोग्नेयश्चतुर्थो वृषभध्वजः पञ्चमः कृत्तिवासाश्च षष्टः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमः ईश्वरो नवमोऽयो दशमः पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठिन्नरः कृतघ्नश्चैव गोघ्नश्च ब्रह्म गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मोच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयः शङ्करोग्नेयश्चतुर्थो वृषभध्वजः कृत्तिवासाश्च षष्टः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमोऽग्नेयो दशमः पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठिन्नरः कृतघ्नश्चैव गोघ्नश्च ब्रह्म गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मोच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयः शङ्करोग्नेयश्च चतुर्थो वृषभध्वजः पञ्चमः कृत्तिवासाश्च षष्टः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमोऽग्नेयो दशमः पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव गोघ्नश्च ब्रह्म गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मोच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयः शङ्करो ज्ञेयश्चतुर्थो वृषभध्वजः पञ्चमः कृत्तिवासाश्च षष्टः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमोऽ दशमः पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठिन्नरः कृतघ्नश्चैव गोघ्नश्च ब्रह्म गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मोच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयः शङ्करोग्नेयश्चतुर्थो वृषभध्वजः पञ्चमः कृत्तिवासाश्च षष्टः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमोऽयो दशमः पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठिन्नरः कृतघ्नश्चैव गोघ्नश्च ब्रह्म गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयः शङ्करोग्नेयश्चतुर्थो वृषभध्वजः पञ्चमः कृत्तिवासाश्च षष्टः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमोऽयो दशमः पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठिन्नरः कृतघ्नश्चैव गोघ्नश्च ब्रह्म गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मोच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयः शङ्करोग्नेयश्चतुर्थो वृषभध्वजः पञ्चमः कृत्तिवासाश्च षष्टः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमोऽनेयो दशमः पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठिन्नरः कृतघ्नश्चैव गोघ्नश्च ब्रह्म गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मोच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयः शङ्करोग्नेयश्चतुर्थो वृषभध्वजः पञ्चमः कृत्तिवासाश्च षष्टः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमोऽग्नेयो दशमः पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव गोघ्नश्च ब्रह्म गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मोच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयः शङ्करो ज्ञेयश्चतुर्थो वृषभध्वजः पञ्चमः कृत्तिवासाश्च षष्टः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमोऽ दशमः पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव गोघ्नश्च ब्रह्म गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मोच्यते सर्वपापेभ्यो रुद्रलोकं स इति श्रीशिवद्वादशनामस्तोत्रं सम्पूर्णम्